तथा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द. दशकं 97 பக்தி பிரார்த்தனா மார்க்கண்டேயர் கதை. त्रैगुण्यात् भिन्नरूपं भवति हि भुवने हीनमत्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतिरिपि सुखं कर्म चाहारभेदाः त्वच्चेत्र त्वन्निषेवादि तुह्यधिक पुनः त्वत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यनेष्टं ततनु भजनतो मंक्षुसिद्धो भवेयम्. त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वधर्तं त्वद्भक्तैः सेव्यमाना अभिचरितचर नाश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगाधि वपि च सममदिः मुच्यमानावमान स्पर्धासूयाति दोषः सततमखिल भूतेषु सम्भूजये त्वां त्रैगुण्यात् भिन्नरूपं भवति हि भुवने हीनमद्योत्तमं यत् ज्ञानं श्रद्धा च कर्ता वसतिरिपि सुखं कर्म चाहारभेदाः त्वच्चेत्र त्वन्निषेवादि तुह्यधिक पुनः त्वत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यनेष्टं तदनु भजनतो मंक्षुसिद्धो भवेयम्. त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वधर्तं त्वद्भक्तैः सेव्यमानान् अभिचरितचरान् आश्रयन् पुण्यदेशान् तस्यौ विप्रे मृगादिषु अभि च सममतिः मुच्यमानावमान स्पर्धासूयाति दोषः सततमखिल भूतेषु सम्भूजये त्वां त्वद्भावो यावतेषु स्फुरति न विशतं तावदेवं ह्युभास्तिं कुर्वन्नैकात्म्यबोधे झटिति विकसति त्वन्मयोऽहं चरेयम् त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश
प्रदिश मम विपो विपो भक्तिमार्गं मनोज्ञं भक्तिमार्गं मनोज्ञं तं चैनं भक्तियोगं त्रडयितु मयि मे सात्यमारोग्यमायुः दिष्ट्या तत्राभिसेव्यं तव चरणमहो भेषजायेव दुक्तं मार्कण्डेयो हि पूर्वं घनगणिकथित त्वादशाब्दायुरुच्चैः सेविद्वा वत्सरं त्वां तव पटनिवहैः द्रावयामासमृद्ध्यं त्वद्भावो यावतेषु स्फुरति न विशतं तावदेवं ह्युपास्तिं कुर्वन्नैगात्म्यबोधे झटिति विकसति त्वन्मयोगं चरेयं त्वद्धर्मस्यास्य धावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विपो भक्तिमार्गं मनोज्ञं तं चैनं भक्तियोगं त्रडयितु मयि मे साध्यमारोग्यमायुः दिष्ट्या तत्राभिसेव्यं तव चरणमहो भेषजायेव दुक्तं मार्कण्डेयो हि पूर्वं घनगणिकथित द्वादशाब्दोरुच्चैः सेविद्वा वत्सरं त्वां तव पटनिवहैः द्रवयामासमृद्ध्यं मार्कण्डेयः चिरायुः स खलु पुनरपि त्वत्परपुष्पभद्रा तीरे निन्येतपस्यन् अतुलसुकरतिः षट्तु मन्वन्तराणि देवेन्द्रसब्दमस्तं सूरयुवतिमरुन् मन्मदैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैः न तु पुनरशकत् त्वज्जनं निर्जयेद्गः प्रीत्या नारायणाख्यः त्वमदनरसकः प्राप्तवानस्य पार्श्वं दुष्ट्या तोष्टूयमानः स तु विवितवरैः लोपितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनरवृणोत् भक्तितृप्तान्तरात्मा माया दुःखान् अभिज्ञस्ततपि मृगयते नूनमाश्चर्यहेतोः मार्कण्डेयगच्चिरायुः सकलु पुनरपि त्वत्परपुष्पभद्रा धीरे निन्येतपस्यन् अतुलशुकरतिः षड्मन्वन्तराणि देवेन्द्रसब्दमस्तं सुरयुवतिमरुन् मन्मदैर्मोहयिष्यन्
योगोष्मप्लुष्यमाणैः न तु पुनरसकत्वज्जनं निर्जयेत्कः प्रीत्या नारायणाख्यः त्वमत नरसकः प्राप्तवानस्य पार्श्वं दुष्ट्या दोष्टूयमानः स तु विविधवरैः लोपितो नानुमेने त्रष्टुं मायां त्वदीयां किल पुनरवृणोत् भक्तिदृप्तान्तरात्मा माया दुःखान् अभिज्ञः तदपि मृगयते नूनमाश्चर्यहेतोः याते त्वय्याशु वाताकुलजलत लद्धोयपूर्णादिकूर्णत् शब्दार्णो राशिमग्ने जगति सधुजले सम्प्रमन् वर्षकोटिः दीनप्रक्षिष्टदूरे वटतलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्कं वतनसरसिजन् यस्तपाताङ्गुलीकं दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतः स्प्रष्टुकामो मुनीन्द्रः श्वासे नान्तर्निविष्टः स्वेसेनान्तर्विविष्टः पुनरिह सकलं दृष्टवान् विष्टबौकं भूयोऽपि श्वासवातैः बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोधादाश्लेष्टुकामः त्वयि विहिततनौ स्वाश्रमे प्राक्वदासीत् यादे त्वय्याशु वाताकुलजलतकलद्धोयपूर्णाधिकूर्णत् शब्दार्णो राशिमग्ने जगति सतुजले सम्प्रमन् वर्षकोटिः दीनप्रक्षिष्टदूरे वटतलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्कं वतनसरसिजन्यस्तपाताङ्गुलीकं दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतः स्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् विष्टबौघं भूयोऽपि श्वासवातैः बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोधादाश्लेष्टुकामः त्वयि विहिततनौ स्वाश्रमे प्राक्वदासीत् गौर्या सार्धं तदग्रे पुरपि तत कतः त्वत्प्रियप्रेक्षणार्थी सिद्धाने वास्यतत्वा स्वयमयमजरा मृत्युधातीन् कतो भूत् एवं तत्सेवयैव स्मररिपुरपि स प्रीयते येन तस्मात् मूर्तित्रयात्मकस्त्वं ननु
ननु सकल नियन्तेति सुव्यक्तमासीत् गौर्या सार्धं तदग्रे पुरपि ततकतः त्वत्प्रियप्रेक्षणार्ति सिद्धानेवास्य दत्त्वा स्वयमय्य मजरा मृत्युताधीनकतोऽभूत् एवं तत्सेवयैव स्मररि पुरपि स प्रीयते येन तस्मात् मूर्तित्रयात्मकस्त्वं ननु सकलनियन्तेति सुव्यक्तमासीत् त्रयंसेऽस्मिन् सत्यलोके वीथिहरिपुरपिन् मन्दिरान्यूर्ध्वमूर्ध्वं देप्योऽभ्यूर्ध्वं तु माया विकृतिविरहितो पातिवैकुण्ठलोकः तत्र त्वं कारणं पश्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्मात्मयात्मा पवनपुरपते पाहि मां सर्वरोगात् त्रयंसेऽस्मिन् सत्यलोके वीथिहरिपुरपिन् मन्दिरान्यूर्ध्वमूर्ध्वं तेभ्योऽभ्यूर्ध्वं तु माया विकृतिविरहितो पातिवैकुण्ठलोकः तत्र त्वं कारणम्भस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्मात्मयात्मा भवनपुरपते पाहि मां सर्वरोगात् श्रीहरये नमः